अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ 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 अमृतेशाय विद्महे रात्रिञ्चराय धीमहि
तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्।
ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि
तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्।
ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि
तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्। ॐ अमृतेशाय विद्महे रात्रिञ्चराय धीमहि तन्नश्चन्द्रः प्रचोदयात्।